तस्यते ते तस्य तस्यते पवित्रपते पवित्रपते ते तस्य तस्यते पवित्रपते ते पवित्रपते पवित्रपते ते ते पवित्रपते पवित्रेण पवित्रेण पवित्रपते ते ते पवित्रपते पवित्रेण पवित्रपते पवित्रेण पवित्रेण पवित्रपते पवित्रपते पवित्रेण यस्मै यस्मै पवित्रेण पवित्रपते पवित्रेण यस्मै पवित्रपतयति पवित्रपते पवित्रेण यस्मै यस्मै पवित्रेण यस्मै कङ्कं यस्मै पवित्रेण यस्मै कम् यस्मै कङ्कं यस्मै यस्मै कं पुने पुने कं यस्मै यस्मै कं पुने कं पुने पुने कङ्कं पुने तत्तत् पुने कङ्कं पुने तत् पुने तत्तत् पुने पुने तच्छकेयकं सकेयं तत् पुने पुने तच्छकेयं तच्छकेयकं सकेयं तत्तच्छकेयमिति सकेयं तत्तच्छकेयमिति सकेयमितेति सकेयकं सकेयमित्याह आहेति सकेयकं सकेयमित्याह इत्याहेति इत्याहाजिडमाजिडमाहेतीत्याहाजिडम् आहाजिडमाजिडमाहाजिडमेवैवाजिडमाहाजिडमेव आजिडमेवैवाजिडमाजिडमेवैतामैतामेवाजिडमाजिडमेवैता आशिषमित्याह शिषम् एवैतामैतामेवैवैतामैतामेवैवैतामेतामैतामाशास्ते बरडा धर्मपतीना एतदेव सर्वं भवति सविता त्वा प्रसवाडागं सुमतामिति हस्तं गृह्णाति प्रसूत्यै ये देवा देवसुवस्थेत्याः यथा यजुरे वैदते महते क्षत्राय महत आधिपत्याय महते जानराज्याजेत्याः आशिषमेवैतामाशास्ते येषवो भरता राजा सोऽभोऽस्माकं ब्राह्मणा नागुं राजेत्याः तस्मात् सोमराजानो ब्राह्मणाः प्रजित्यन्नाम राज्यमधादेत्याः राज्यमेवास्मिन् प्रतिदधाति ओ